श्री स्वामी समर्थ. नमस्कार. आज आपण शिक्षणासाठी किंवा विद्याप्राप्तीसाठी विद्यार्थ्यांना अत्यंत प्रभावी सेवा बघणार आहोत. ही प्रभावी सेवा आहे, ही अत्यंत दुर्मिळ कार्तिकेय स्वामींसाठीची सेवा आहे. ही सेवा आपल्याला 28 दिवस करायची आहे. जर ही सेवा आपण कार्तिक महिन्यात 28 दिवस केली तर ही अत्यंत फलदायी ठरते. संपूर्ण सेवा जाणून घेण्यासाठी व्हिडिओ शेवटपर्यंत बघावा. अजून जर चॅनलवर आपण नवीन असाल तर कृपया चॅनलला सबस्क्राईब करा, जेणेकरून नवीन व्हिडिओ आल्यास आपल्याला लगेच नोटिफिकेशन येईल आणि सर्वांनी आपल्या व्हिडिओला जास्तीत जास्त शेअर, लाईक आणि कमेंट करा. पुढील स्क्रीनवर आपल्याला जे यंत्र दिसत आहे ते आपल्याला एका पांढऱ्या कागदावर लिहून घ्यायचे आहे. कागदावर यंत्र लिहून झाल्यावर आपल्याला त्याची पंचोपचार पूजा करायची आहे. म्हणजेच त्याला हळद, कुंकू, अक्षता, धूप आणि दीप ओवाळून घ्यायचा आहे. ह्या कागदावर आपल्याला 28 दिवस सेवा करायची आहे. नंतर हा कागद आपण जवळ ठेवू शकतो किंवा एखाद्या ताईतात ठेवून तो आपण गळ्यात धारण करू शकतो. आता आपण ह्या कागदावर दररोज सेवा कुठली करावी हे बघूया. श्री स्वामी समर्थ मंत्र, सूर्य मंत्र, सरस्वती मंत्र, गायत्री मंत्र या सर्व मंत्रांचा जप आपल्याला प्रत्येकी 5 मिनिटे करावा किंवा एक माळ करावा. त्यानंतर गणपती अथर्व शीर्षाचे एक वेळा पठन करावे. या सर्व मंत्र स्तोत्रांची लिंक्स मी वर I button वर देत आहे आणि ह्या सेवेसाठी आपण डिस्क्रिप्शन बॉक्स मध्येही चेक करावे. सर्व सेवा डिस्क्रिप्शन बॉक्स मध्ये एकत्रितपणे देत आहे. तसेच आपल्याला प्रज्ञा विवर्धन स्तोत्राचे 28 वेळा पठन करायचे आहे. ही सर्व सेवा 28 दिवस करावी. ह्या सेवेमुळे कुठल्याही वयोगटातील विद्यार्थी, स्पर्धा परीक्षा देणाऱ्या विद्यार्थ्यांनाही याचा फायदा होतो. त्यामुळे प्रत्येक विद्यार्थ्याने ही सेवा आवर्जून कार्तिक महिन्यात करावी. श्री स्कंद उवाच. योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानिः स्वामी शङ्कर सम्भवः गाङ्गेयस्ताम्रचूडस्य ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः क्रौञ्चारातिषडाननः शब्दब्रह्मा स्वरूपश्च सिद्धः सरस्वतो गुरुः सनत्कुमारो भगवान् भोगमोक्षं प्रदप्रभुः शरजन्मागनादीश पूर्वजो मुक्तिमार्गकृत सर्वगणप्रणेता च वाञ्छितार्थ प्रदर्शनः अष्टविंशति नामानि मदीयानि च यः पठेत् प्रत्युषे श्रद्धायुक्तो मुको वाचस्पतिर्भवेत् महामन्त्रयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा. इति श्री स्कंद पुराणे कार्तिकेय महात्म्ये प्रज्ञा विवर्धन स्तोत्रं सम्पूर्णम्. श्री स्कंद उवाच. योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानिः स्वामी शङ्कर सम्भवः गाङ्गेयस्ताम्रचूडस्य ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः क्रौञ्चारातिषडाननः शब्दब्रह्मा स्वरूपश्च सिद्धः सरस्वतो गुरुः सनत्कुमारो भगवान् भोगमोक्षं प्रदप्रभुः शरजन्मागनादीश पूर्वजो मुक्तिमार्गकृत सर्वगणप्रणेता च वाञ्छितार्थ प्रदर्शनः अष्टविंशति नामानि मदीयानि च यः पठेत् प्रत्युषे श्रद्धायुक्तो मुको वाचस्पतिर्भवेत् महामन्त्रयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा. इति श्री स्कंद पुराणे कार्तिकेय महात्म्ये प्रज्ञा विवर्धन स्तोत्रं सम्पूर्णम्. श्री स्कंद उवाच. योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानिः स्वामी शङ्कर सम्भवः गाङ्गेयस्ताम्रचूडस्य ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः क्रौञ्चारातिषडाननः शब्दब्रह्मा स्वरूपश्च सिद्धः सरस्वतो गुरुः सनत्कुमारो भगवान् भोगमोक्षं प्रदप्रभुः शरजन्मागनादीश पूर्वजो मुक्तिमार्गकृत सर्वगणप्रणेता च वाञ्छितार्थ प्रदर्शनः अष्टविंशति नामानि मदीयानि च यः पठेत् प्रत्युषे श्रद्धायुक्तो मुको वाचस्पतिर्भवेत् महामन्त्रयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा. इति श्री स्कंद पुराणे कार्तिकेय महात्म्ये प्रज्ञा विवर्धन स्तोत्रं सम्पूर्णम्. श्रीस्कन्द उवाच। योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानिः स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडस्य ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः क्रौचारातिषडाननः शब्दब्रह्मा स्वरूपश्च सिद्धः सरस्वतो गुरुः सनत्कुमारो भगवान् भोगमोक्षं प्रदप्रभुः शरजन्मागनादीश पूर्वजो मुक्तिमार्गकृत सर्वगणप्रणेता च वाञ्छितार्थ प्रदर्शनः 28 नामानि मदीयानि च यः पठेत् प्रत्युषे श्रद्धायुक्तो मुको वाचस्पतिर्भवेत् महामन्त्रयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा। इति श्रीस्कन्दपुराणे कार्तिकेय महात्म्ये प्रज्ञा विवर्धन स्तोत्रं सम्पूर्णम्। श्रीस्कन्द उवाच। योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानिः स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडस्य ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः क्रौचारातिषडाननः शब्दब्रह्मा स्वरूपश्च सिद्धः सरस्वतो गुरुः सनत्कुमारो भगवान् भोगमोक्षं प्रदप्रभुः शरजन्मागनादीश पूर्वजो मुक्तिमार्गकृत सर्वगणप्रणेता च वाञ्छितार्थ प्रदर्शनः 28 नामानि मदीयानि च यः पठेत् प्रत्युषे श्रद्धायुक्तो मुको वाचस्पतिर्भवेत् महामन्त्रयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा। इति श्रीस्कन्दपुराणे कार्तिकेय महात्म्ये प्रज्ञा विवर्धन स्तोत्रं सम्पूर्णम्। श्रीस्कन्द उवाच। योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानिः स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडस्य ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः क्रौचारातिषडाननः शब्दब्रह्मा स्वरूपश्च सिद्धः सरस्वतो गुरुः सनत्कुमारो भगवान् भोगमोक्षं प्रदप्रभुः शरजन्मागनादीश पूर्वजो मुक्तिमार्गकृत सर्वगणप्रणेता च वाञ्छितार्थ प्रदर्शनः 28 नामानि मदीयानि च यः पठेत् प्रत्युषे श्रद्धायुक्तो मुको वाचस्पतिर्भवेत् महामन्त्रयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा। इति श्रीस्कन्दपुराणे कार्तिकेय महात्म्ये प्रज्ञा विवर्धन स्तोत्रं सम्पूर्णम्। श्रीस्कन्द उवाच। योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानिः स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडस्य ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः क्रौचारातिषडाननः शब्दब्रह्मा स्वरूपश्च सिद्धः सरस्वतो गुरुः सनत्कुमारो भगवान् भोगमोक्षं प्रदप्रभुः शरजन्मागनादीश पूर्वजो मुक्तिमार्गकृत सर्वगणप्रणेता च वाञ्छितार्थ प्रदर्शनः 28 नामानि मदीयानि च यः पठेत् प्रत्युषे श्रद्धायुक्तो मुको वाचस्पतिर्भवेत् महामन्त्रयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा। इति श्रीस्कन्दपुराणे कार्तिकेय महात्म्ये प्रज्ञा विवर्धन स्तोत्रं सम्पूर्णम्। श्रीस्कन्द उवाच। योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानिः स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडस्य ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः क्रौचारातिषडाननः शब्दब्रह्मा स्वरूपश्च सिद्धः सरस्वतो गुरुः सनत्कुमारो भगवान् भोगमोक्षं प्रदप्रभुः शरजन्मागनादीश पूर्वजो मुक्तिमार्गकृत सर्वगणप्रणेता च वाञ्छितार्थ प्रदर्शनः 28 नामानि मदीयानि च यः पठेत् प्रत्युषे श्रद्धायुक्तो मुको वाचस्पतिर्भवेत् महामन्त्रयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा। इति श्रीस्कन्दपुराणे कार्तिकेय महात्म्ये प्रज्ञा विवर्धन स्तोत्रं सम्पूर्णम्। श्रीस्कन्द उवाच। योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानिः। सेनानिः स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडस्य ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः क्रौचारातिषडाननः शब्दब्रह्मा स्वरूपश्च सिद्धः सरस्वतो गुरुः सनत्कुमारो भगवान् भोगमोक्षं प्रदप्रभुः शरजन्मागनादीश पूर्वजो मुक्तिमार्गकृत सर्वगणप्रणेता च वाञ्छितार्थ प्रदर्शनः 28 नामानि मदीयानि च यः पठेत् प्रत्युषे श्रद्धायुक्तो मुको वाचस्पतिर्भवेत् महामन्त्रयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा इति श्रीस्कन्दपुराणे कार्तिकेय महात्म्ये प्रज्ञा विवर्धन स्तोत्रं सम्पूर्णम्। श्रीस्कन्द उवाच। योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानिः स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडस्य ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः क्रौचारातिषडाननः शब्दब्रह्मा स्वरूपश्च सिद्धः सरस्वतो गुरुः सनत्कुमारो भगवान् भोगमोक्षं प्रदप्रभुः शरजन्मागनादीश पूर्वजो मुक्तिमार्गकृत सर्वगणप्रणेता च वाञ्छितार्थ प्रदर्शनः 28 नामानि मदीयानि च यः पठेत् प्रत्युषे श्रद्धायुक्तो मुको वाचस्पतिर्भवेत् महामन्त्रयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा इति श्रीस्कन्दपुराणे कार्तिकेय महात्म्ये प्रज्ञा विवर्धन स्तोत्रं सम्पूर्णम्। श्रीस्कन्द उवाच। योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानिः स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडस्य ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः क्रौचारातिषडाननः शब्दब्रह्मा स्वरूपश्च सिद्धः सरस्वतो गुरुः सनत्कुमारो भगवान् भोगमोक्षं प्रदप्रभुः शरजन्मागनादीश पूर्वजो मुक्तिमार्गकृत सर्वगणप्रणेता च वाञ्छितार्थ प्रदर्शनः 28 नामानि मदीयानि च यः पठेत् प्रत्युषे श्रद्धायुक्तो मुको वाचस्पतिर्भवेत् महामन्त्रयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा इति श्रीस्कन्दपुराणे कार्तिकेय महात्म्ये प्रज्ञा विवर्धन स्तोत्रं सम्पूर्णम्। श्रीस्कन्द उवाच। योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानिः स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडस्य ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः क्रौचारातिषडाननः शब्दब्रह्मा स्वरूपश्च सिद्धः सरस्वतो गुरुः सनत्कुमारो भगवान् भोगमोक्षं प्रदप्रभुः शरजन्मागनादीश पूर्वजो मुक्तिमार्गकृत सर्वगणप्रणेता च वाञ्छितार्थ प्रदर्शनः 28 नामानि मदीयानि च यः पठेत् प्रत्युषे श्रद्धायुक्तो मुको वाचस्पतिर्भवेत् महामन्त्रयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा इति श्रीस्कन्दपुराणे कार्तिकेय महात्म्ये प्रज्ञा विवर्धन स्तोत्रं सम्पूर्णम्। श्रीस्कन्द उवाच। योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानिः स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडस्य ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः क्रौचारातिषडाननः शब्दब्रह्मा स्वरूपश्च सिद्धः सरस्वतो गुरुः सनत्कुमारो भगवान् भोगमोक्षं प्रदप्रभुः शरजन्मागनादीश पूर्वजो मुक्तिमार्गकृत सर्वगणप्रणेता च वाञ्छितार्थ प्रदर्शनः 28 नामानि मदीयानि च यः पठेत् प्रत्युषे श्रद्धायुक्तो मुको वाचस्पतिर्भवेत् महामन्त्रयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा इति श्रीस्कन्दपुराणे कार्तिकेय महात्म्ये प्रज्ञा विवर्धन स्तोत्रं सम्पूर्णम्। श्रीस्कन्द उवाच। योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानिः स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडस्य ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः। अतिरुमा पुत्रः क्रौचारातिषडाननः शब्दब्रह्मा स्वरूपश्च सिद्धः सरस्वतो गुरुः सनत्कुमारो भगवान् भोगमोक्षं प्रदप्रभुः शरजन्मागनादीश पूर्वजो मुक्तिमार्गकृत सर्वगणप्रणेता च वाञ्छितार्थ प्रदर्शनः अष्टविंशति नामानि मदीयानि च यः पठेत् प्रत्युषे श्रद्धायुक्तो मुको वाचस्पतिर्भवेत् महामन्त्रयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा इति श्री स्कंदपुराणे कार्तिकेय महात्म्ये प्रज्ञा विवर्धन स्तोत्रं सम्पूर्णम्। श्री स्कंद उवाच। योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानिः स्वामी शङ्कर सम्भवः गाङ्गेयस्ताम्रचूडस्य ब्रह्मचारी शिखिध्वजः तारकारिरुमा पुत्रः क्रौचारातिषडाननः शब्दब्रह्मा स्वरूपश्च सिद्धः सरस्वतो गुरुः सनत्कुमारो भगवान् भोगमोक्षं प्रदप्रभुः शरजन्मागनादीश पूर्वजो मुक्तिमार्गकृत सर्वगणप्रणेता च वाञ्छितार्थ प्रदर्शनः अष्टविंशति नामानि मदीयानि च यः पठेत् प्रत्युषे श्रद्धायुक्तो मुको वाचस्पतिर्भवेत् महामन्त्रयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा इति श्री स्कंदपुराणे कार्तिकेय महात्म्ये प्रज्ञा विवर्धन स्तोत्रं सम्पूर्णम्। श्री स्कंद उवाच। योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानिः स्वामी शङ्कर सम्भवः गाङ्गेयस्ताम्रचूडस्य ब्रह्मचारी शिखिध्वजः तारकारिरुमा पुत्रः क्रौचारातिषडाननः शब्दब्रह्मा स्वरूपश्च सिद्धः सरस्वतो गुरुः सनत्कुमारो भगवान् भोगमोक्षं प्रदप्रभुः शरजन्मागनादीश पूर्वजो मुक्तिमार्गकृत सर्वगणप्रणेता च वाञ्छितार्थ प्रदर्शनः अष्टविंशति नामानि मदीयानि च यः पठेत् प्रत्युषे श्रद्धायुक्तो मुको वाचस्पतिर्भवेत् महामन्त्रयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा इति श्री स्कंदपुराणे कार्तिकेय महात्म्ये प्रज्ञा विवर्धन स्तोत्रं सम्पूर्णम्। श्री स्कंद उवाच। योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानिः स्वामी शङ्कर सम्भवः गाङ्गेयस्ताम्रचूडस्य ब्रह्मचारी शिखिध्वजः तारकारिरुमा पुत्रः क्रौचारातिषडाननः शब्दब्रह्मा स्वरूपश्च सिद्धः सरस्वतो गुरुः सनत्कुमारो भगवान् भोगमोक्षं प्रदप्रभुः शरजन्मागनादीश पूर्वजो मुक्तिमार्गकृत सर्वगणप्रणेता च वाञ्छितार्थ प्रदर्शनः अष्टविंशति नामानि मदीयानि च यः पठेत् प्रत्युषे श्रद्धायुक्तो मुको वाचस्पतिर्भवेत् महामन्त्रयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा इति श्री स्कंदपुराणे कार्तिकेय महात्म्ये प्रज्ञा विवर्धन स्तोत्रं सम्पूर्णम्। श्री स्कंद उवाच। योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानिः स्वामी शङ्कर सम्भवः गाङ्गेयस्ताम्रचूडस्य ब्रह्मचारी शिखिध्वजः तारकारिरुमा पुत्रः क्रौचारातिषडाननः शब्दब्रह्मा स्वरूपश्च सिद्धः सरस्वतो गुरुः सनत्कुमारो भगवान् भोगमोक्षं प्रदप्रभुः शरजन्मागनादीश पूर्वजो मुक्तिमार्गकृत सर्वगणप्रणेता च वाञ्छितार्थ प्रदर्शनः अष्टविंशति नामानि मदीयानि च यः पठेत् प्रत्युषे श्रद्धायुक्तो मुको वाचस्पतिर्भवेत् महामन्त्रयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा इति श्री स्कंदपुराणे कार्तिकेय महात्म्ये प्रज्ञा विवर्धन स्तोत्रं सम्पूर्णम्। श्री स्कंद उवाच। योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानिः स्वामी शङ्कर सम्भवः गाङ्गेयस्ताम्रचूडस्य ब्रह्मचारी शिखिध्वजः तारकारिरुमा पुत्रः क्रौचारातिषडाननः शब्दब्रह्मा स्वरूपश्च सिद्धः सरस्वतो गुरुः। सनत्कुमारो भगवान् भोगमोक्षं प्रदप्रभुः। शरजन्मागनादीश पूर्वजो मुक्तिमार्गकृत सर्वगणप्रणेताच वाञ्छितार्थ प्रदर्शनः। 28 नामानि मदीयानि च यः पठेत् प्रत्युषे श्रद्धायुक्तो मुको वाचस्पतिर्भवेत्। महामन्त्रयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा। इति श्री स्कंदपुराणे कार्तिकेय महात्म्ये प्रज्ञा विवर्धन स्तोत्रं सम्पूर्णम्। श्री स्कंद उवाच। योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानिः स्वामी शङ्कर सम्भवः। गाङ्गेयस्ताम्रचूडस्य ब्रह्मचारी शिखिध्वजः तारकारिरुमा पुत्रः क्रौचारातिषडाननः। शब्द ब्रह्मा स्वरूपश्च सिद्धः सरस्वतो गुरुः। सनत्कुमारो भगवान् भोगमोक्षं प्रदप्रभुः। शरजन्मागनादीश पूर्वजो मुक्तिमार्गकृत सर्वगणप्रणेताच वाञ्छितार्थ प्रदर्शनः। 28 नामानि मदीयानि च यः पठेत् प्रत्युषे श्रद्धायुक्तो मुको वाचस्पतिर्भवेत्। महामन्त्रयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा। इति श्री स्कंदपुराणे कार्तिकेय महात्म्ये प्रज्ञा विवर्धन स्तोत्रं सम्पूर्णम्। श्री स्कंद उवाच। योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानिः स्वामी शङ्कर सम्भवः। गाङ्गेयस्ताम्रचूडस्य ब्रह्मचारी शिखिध्वजः तारकारिरुमा पुत्रः क्रौचारातिषडाननः। शब्द ब्रह्मा स्वरूपश्च सिद्धः सरस्वतो गुरुः। सनत्कुमारो भगवान् भोगमोक्षं प्रदप्रभुः। शरजन्मागनादीश पूर्वजो मुक्तिमार्गकृत सर्वगणप्रणेताच वाञ्छितार्थ प्रदर्शनः। 28 नामानि मदीयानि च यः पठेत् प्रत्युषे श्रद्धायुक्तो मुको वाचस्पतिर्भवेत्। महामन्त्रयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा। इति श्री स्कंदपुराणे कार्तिकेय महात्म्ये प्रज्ञा विवर्धन स्तोत्रं सम्पूर्णम्। श्री स्कंद उवाच। योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानिः स्वामी शङ्कर सम्भवः। गाङ्गेयस्ताम्रचूडस्य ब्रह्मचारी शिखिध्वजः तारकारिरुमा पुत्रः क्रौचारातिषडाननः। शब्द ब्रह्मा स्वरूपश्च सिद्धः सरस्वतो गुरुः। सनत्कुमारो भगवान् भोगमोक्षं प्रदप्रभुः। शरजन्मागनादीश पूर्वजो मुक्तिमार्गकृत सर्वगणप्रणेताच वाञ्छितार्थ प्रदर्शनः। 28 नामानि मदीयानि च यः पठेत् प्रत्युषे श्रद्धायुक्तो मुको वाचस्पतिर्भवेत्। महामन्त्रयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा। इति श्री स्कंदपुराणे कार्तिकेय महात्म्ये प्रज्ञा विवर्धन स्तोत्रं सम्पूर्णम्। श्री स्कंद उवाच। योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानिः स्वामी शङ्कर सम्भवः। गाङ्गेयस्ताम्रचूडस्य ब्रह्मचारी शिखिध्वजः तारकारिरुमा पुत्रः क्रौचारातिषडाननः। शब्द ब्रह्मा स्वरूपश्च सिद्धः सरस्वतो गुरुः। सनत्कुमारो भगवान् भोगमोक्षं प्रदप्रभुः। शरजन्मागनादीश पूर्वजो मुक्तिमार्गकृत सर्वगणप्रणेताच वाञ्छितार्थ प्रदर्शनः। 28 नामानि मदीयानि च यः पठेत् प्रत्युषे श्रद्धायुक्तो मुको वाचस्पतिर्भवेत्। महामन्त्रयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा। इति श्री स्कंदपुराणे कार्तिकेय महात्म्ये प्रज्ञा विवर्धन स्तोत्रं सम्पूर्णम्। श्री स्कंद उवाच। योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानिः स्वामी शङ्कर सम्भवः। गाङ्गेयस्ताम्रचूडस्य ब्रह्मचारी शिखिध्वजः तारकारिरुमा पुत्रः क्रौचारातिषडाननः। शब्द ब्रह्मा स्वरूपश्च सिद्धः सरस्वतो गुरुः। सनत्कुमारो भगवान् भोगमोक्षं प्रदप्रभुः। शरजन्मागनादीश पूर्वजो मुक्तिमार्गकृत। सर्व गणप्रणेताच वाञ्छितार्थ प्रदर्शन। अष्टविंशति नामानि मदीयानि च यः पठेत् प्रत्युषे श्रद्धायुक्तो मुको वाचस्पतिर्भवेत्। महामन्त्रयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा। इति श्री स्कंद पुराणे कार्तिकेय महात्म्ये प्रज्ञा विवर्धन स्तोत्रं संपूर्णम्। श्री स्कंद उवाच। योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानिः स्वामी शङ्कर सम्भवः गाङ्गेयस्ताम्रचूडस्य ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः क्रौचारातिषडाननः शब्दब्रह्मा स्वरूपश्च सिद्धः सरस्वतो गुरुः सनत्कुमारो भगवान् भोगमोक्षं प्रदप्रभुः शरजन्मागनादीश पूर्वजो मुक्तिमार्गकृत सर्वगणप्रणेताच वाञ्छितार्थ प्रदर्शनः। अष्टविंशति नामानि मदीयानि च यः पठेत् प्रत्युषे श्रद्धायुक्तो मुको वाचस्पतिर्भवेत्। महामन्त्रयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा। इति श्री स्कंद पुराणे कार्तिकेय महात्म्ये प्रज्ञा विवर्धन स्तोत्रं संपूर्णम्। श्री स्कंद उवाच। योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानिः स्वामी शङ्कर सम्भवः गाङ्गेयस्ताम्रचूडस्य ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः क्रौचारातिषडाननः शब्दब्रह्मा स्वरूपश्च सिद्धः सरस्वतो गुरुः सनत्कुमारो भगवान् भोगमोक्षं प्रदप्रभुः शरजन्मागनादीश पूर्वजो मुक्तिमार्गकृत सर्वगणप्रणेताच वाञ्छितार्थ प्रदर्शनः। अष्टविंशति नामानि मदीयानि च यः पठेत् प्रत्युषे श्रद्धायुक्तो मुको वाचस्पतिर्भवेत्। महामन्त्रयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा। इति श्री स्कंद पुराणे कार्तिकेय महात्म्ये प्रज्ञा विवर्धन स्तोत्रं संपूर्णम्। श्री स्कंद उवाच। योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानिः स्वामी शङ्कर सम्भवः गाङ्गेयस्ताम्रचूडस्य ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः क्रौचारातिषडाननः शब्दब्रह्मा स्वरूपश्च सिद्धः सरस्वतो गुरुः सनत्कुमारो भगवान् भोगमोक्षं प्रदप्रभुः शरजन्मागनादीश पूर्वजो मुक्तिमार्गकृत सर्वगणप्रणेताच वाञ्छितार्थ प्रदर्शनः। अष्टविंशति नामानि मदीयानि च यः पठेत् प्रत्युषे श्रद्धायुक्तो मुको वाचस्पतिर्भवेत्। महामन्त्रयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा। इति श्री स्कंद पुराणे कार्तिकेय महात्म्ये प्रज्ञा विवर्धन स्तोत्रं संपूर्णम्। श्री स्कंद उवाच। योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानिः स्वामी शङ्कर सम्भवः गाङ्गेयस्ताम्रचूडस्य ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः क्रौचारातिषडाननः शब्दब्रह्मा स्वरूपश्च सिद्धः सरस्वतो गुरुः सनत्कुमारो भगवान् भोगमोक्षं प्रदप्रभुः शरजन्मागनादीश पूर्वजो मुक्तिमार्गकृत सर्वगणप्रणेताच वाञ्छितार्थ प्रदर्शनः। अष्टविंशति नामानि मदीयानि च यः पठेत् प्रत्युषे श्रद्धायुक्तो मुको वाचस्पतिर्भवेत्। महामन्त्रयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा। इति श्री स्कंद पुराणे कार्तिकेय महात्म्ये प्रज्ञा विवर्धन स्तोत्रं संपूर्णम्। आपल्याला जर ह्या सेवेचा लाभ झाला असेल तर कृपया आपल्या चॅनलला सबस्क्राईब, शेअर आणि लाईक करावे। पुढे येणाऱ्या स्क्रीनवर व्हिडिओमध्ये गणपती अथर्व शीर्षाचे एक वेळा पठण आणि ही सेवा संपन्न होण्यासाठी सर्व स्तोत्र मंत्रांची एक प्लेलिस्ट देत आहे। त्या प्लेलिस्ट वर क्लिक केल्यास आपण सोबत ही सेवा पठण करू शकता, जेणेकरून सोप्या पद्धतीने आपल्याकडनं ही सेवा घडेल। श्री स्वामी समर्थ।